आगतः चित्रं कस्य दृश्यते। प्रणम्यन्ते स्वामीजि। नारायण नारायण रीति के शर्मा अपलत। अच्छा है। तस्मिन् न भगवो अपाणिपादादिश्रवणम् अपि दर्शनादियोग्य पाणिपादाद्यभावः अभिप्रायम् इति उपपत्तिः सूचिता भवति। ननु अधिकरणान्तरेषु सूत्रे पादसङ्गतिसूचनार्थं विशेषणानां नास्ति। किमर्थम् अस्मिन्नधिकरणे तत्कृतः? भेदविपदेशाभ्यां तत्र विशेषणं नास्ति। किमर्थम् अत्र अस्मिन्नधिकरणे तत्कृतं? ननु अधिकरणान्तरेषु सूत्रेषु सूत्रे पादसङ्गतिसूचनार्थं विशेषणं नास्ति। किमर्थम्? अच्छा, पूज्यते पूर्वपक्षे स्पष्टानां ब्रह्मश्रुतिलिङ्गवाक्यानाम् अक्षरात् परे अनवयो अभिमतः। तेन स्पष्ट ब्रह्मलिंगवाक्य चिंतनार्थे तृतीय पाद एव अस्याधिकरण संगति न द्वितीय पाद इति शंका उन्विषते। यह अस्माभिः विचारितम्। क्यों जी? तो एनमपि निगदेन यावत् तत्र भवता पठ्यते, केवलं पाठमात्रं परि सन्ति किं निर्गता वा? स्वापि न च स्मार्तं विद्यस्मात् विशेषण भेद विविदेशाभ्यां च नेचरो न च स्मार्तम् इति पूर्वाधिकरण सूत्रे प्रकृतो प्रधान शरीराओ इतर शब्देन परामृश्यते। तत्र प्रधान पक्ष निराकरणार्थतया विशेषण व्यपदेशं व्याचष्टे अत्र इति। तच्चान्यच्चेति तत्सामान्यतः प्रतिपाद्य विशेषणत्वेन श्रुतं सर्वविज्ञान प्रतिज्ञादिकम् अन्यच्च अक्षरात् परस्य पुरुषस्य साक्षात् विशेषणत्वेन श्रुतं एवं रूपं प्रधान व्यावर्तनक्षम अक्षमम् इह सूत्रे विशेषण शब्देन उक्तम् इत्यर्थः। स बाह्याभ्यंतर इत्यत्र स इति पुरुष विशेषणं यथा सुदीप्ताद् इति मंत्र प्रकृत भूत योन्यक्षर परामर्शे साक्षात् अक्षरात् परस्य विशेषणम् न च बाह्याभ्यंतर सहित इत्यर्थकं तदैक पदत्वेन योजनीयं वैयर्थ्यात्। बाह्याभ्यंतर इति सर्वगतत्वोक्त्यैव बाह्याभ्यंतर सकल वस्तु संसर्ग सिद्धेः। भिन्न पदत्वेत अक्षरात् परतः पुरुष एव प्रकृत भूतयोन्यक्षरं न तु परत्वावधि भूतम् अक्षरमिति प्रत्यायनेन सार्थकत्वात्। एवं च भूतयोन्यक्षर परामर्शित पदसामानाधिकरण्येन अक्षरात् परत इत्यतः प्राचीनेन येनाक्षरम् इत्यक्षर पुरुष पद समानाधिकरण अनुग्रहीतेन अक्षरात् परतः पुरुषो भूतयोन्यक्षरम् इति स्थिते तद अवरतया ततो भेदेन व्यपदिश्यमानम् अक्षरं प्रधानम् इति न तद्भूतयोन्यक्षरम् इति सिद्ध्यति इति भावः। अक्षरात् परत इति पूर्वपक्ष उक्तरीत्या न समानम् अक्षरम् इत्यादिना इत्यक्षर पुरुष पद समानाधिकरण्या अनुग्रहीतेन अक्षरात् परतः पुरुषो भूतयोन्यक्षरम् इति स्थिते तदवरतया ततो भेदेन विपदिश्यमानम् अक्षरं प्रधानम् इति न तद्भूतयोन्यक्षरम् इति सिद्ध्यति इति भावः। इति पूर्वपक्षः एव। अक्षरात् पर इति पूर्वपक्ष उक्तरीत्या न समानाधिकरणे पंचम्यौ कारणस्य कार्यवर्गापेक्षया पूर्ववर्तित्वादिरूपस्य परत्वस्य प्रसिद्धत्वात्। किन्तु व्यधिकरणे तेन प्रधानात् परो जीवो लभ्यत इति तदपेक्षया नद्यते तस्य एष तद्यपेक्षया वचन बलात् कर्मण एव तत्फलम् इति सिद्धान्तिनापि स्वीकरणीयम् इत्येव पूर्वपक्षः। यक्षमाणो हवै भगवन्तोऽहमस्मि यावदैकैकस्मादित्विजेधनं दास्यामि तावत् भगवद्भ्यो दास्यामि वसन्तु भगवन्त इति प्रार्थितवन्तं कैकेय्यराजं प्रति आत्मानम् एव एनं वैश्वानरं सम्प्रति अध्येषि तमेव नो ब्रूहीति
ये धनलिप्सां विना वैश्वानर विद्या प्रकारस्यैव प्रश्नतः प्रश्नः तस्य पूर्णायु प्राप्ति फलकत्वात् उपपद्यते। अग्रे पठ्यताम्। वाजसनेय शाखायां हि अस्य हस्तफलकत्वम् उक्तम्। भवतां ध्वनिः न आयात्। जी स्वामीचरण। अ, यक्षमा यक्षमाणो हवै भगवन्तं अहमस्मि यावदैक एकैक अस्मारित्विजे धनं दास्यामि तावद् भगवद् भगवद्भ्यो दास्यामि वसन्तु भगवन्त इति प्रार्थितवन्तं कैकेयराजं प्रत्यात्मानम् एव इमं वैश्वानरं सम्प्रत्यध्येषि तमेव नो ब्रूहि इति धनलिप्सां विना वैश्वानरविद्याप्रकारस्यैव प्रश्नः तस्य पूर्णायुः प्राप्तिफलकत्वात् उपपद्यते। वाजसनेयी शाखायां हि अ, अस् अस्याः तत्फलकत्वम् उक्तम्। अपपुनर्मृत्युं जयति सर्वम् आयुः आयुर् आयुः इति। आयुरीति जी अपपुनर्मृत्युं जयति सर्वम् आयुरेति इति। ये अप किमोचि छन्दसि परेपि ते प्राग्धातु छन्दसि परेपि पुनः अपमृत्युं जयति सर्वमायुरेति इत्यस्य वैश्वानरविद्यायाः फलम्। विमूढत्वादिकं द्विवैश्वानरत्वादिकम् इत्यादिवत् कल्पनामात्ररूपं जाठराग्नौ अपि सम्भवति। एवं हि उपाख्यायते एवं औपमन्यवादयः। उपाख्यायते उपमन्यवादयः पञ्चमहर्षयः को न आत्मा किं ब्रह्म इति मीमांसित्वा निश्चयम् अलभमाना वैश्वानरोपासना परम् उद्दालकं गत्वा तेनापि तस्याम् अकृष्णवेदिनाम् अश्वपतिः केकयो वैश्वानरम् उपास्ते तमभ्यागच्छाम् इत्युक्ताः उद्दालकः षष्ठास्तम् अभिजग्मुः। स च तेषां ज्ञानं परीक्ष्य ततो वक्तव्यशेषं वक्षम् इति अभिसन्धाय औपमन्यव कं तु आत्मानम् उपास्ये इत्यादिना तान् षडपि ऋषीन् क्रमेण पृष्ट्वा तैः दिवमेव भगवो राजन् इत्यादिभिः यथाक्रमं दिवसूर्यानीलाकाशजलावनीषु वैश्वानरबुद्ध्या तैः उपास्यमानतयोक्तासु दिवादयो वैश्वानरं प्रति मूर्धचक्षुः प्राण मध्य मूत्रस्थानपादावयवत्वेन उपास्याः। मूत्रस्थानं बस्तिरेवरयि पृथ्वीपादौ उदाः वेदे लोमान् तस्य वा एतस्यात्मनो वैश्वानरस्य मूर्धैव्यसुतेज चक्षुर्विश्वरूपं प्राणः पृथग्वर्त्मात्मा सन्देहो बहुलम् उपस्थिरेवरयि पृथ्वीपादौ उराः वेदिर्लोमानि इत्येव भवति वैश्वानरविद्या। तु अस्य अवयवत्वेन उपास्याः न तु वैश्वानरत्वेन इति व्यस्तोपासनयाः प्रतिषिध्य। व्यस्तोपासनया प्रतिषेधः कथं? तो यदि मम पार्श्वे औपमन्यव इत्यादयः पञ्चऋषयः केनचित् केवलं चक्षुमात्रम् एव आराध्यते, केनचित् मूर्धा एव आराध्यते, केनचित् केवलं प्राणमात्रम् आराध्यते। तो तत्र ब्रवीति उद्दालकः यत्नि उद्दालकषष्ठाः तम् अभिजग्मुः कम् अश्वपतिं वैश्वानरोपासकं प्रति गत्वा यदि त्वं तावन्मात्रम् एव उपास्य मम पार्श्वे आगमिष्यत तव मूर्धा व्यपतिष्यत तव चक्षुंसि व्यपतिष्यन् एवं व्यस्तोपासनाया यस्य आख्यानकं भवता कदाचित् अधीतं न अधीतमपि कदाचित् लब्धावसरः एषामपि अध्ययनं करणीयम्। व्यस्तोपासनाः प्रतिषिध्य समस्तोपासनाविषयस्य वैश्वानरस्य प्राग् उपक्षिप्तं विमूढत्वादिविशिष्टरूपम् एकीकृत्य उपदिदेश मूर्धैव स्तेजा इत्यादि। अग्रे पठ्यते। जी अ, क्रमेण पृष्ट्वा तैः दिवमेव भगवो राजन् इत्यादिभिः यथाक्रमं दिवसूर्यानीलाकाशजलावनीषु
वैश्वानरबुद्ध्या तैः उपास्यमानतया उक्ताशोधिवादयो वैश्वानरं प्रति मूर्धचक्षुः प्राणमध्यमूत्रस्थानपादावयवत्वेन उपास्याः न तु वैश्वानरत्वेन इति व्यस्तोपासनाः प्रतिषिध्य समस्तोपासनाविषयस्य वैश्वानरस्य प्राग् उक्षिप्तं द्युमूर्धत्वादि विशिष्टरूपम् एकीकृत्य उपदिदेश मूर्धैव सुत्तेजा इत्यादिना इति। एवं च द्युप्रभृतिषु यथा वैश्वानरत्वं कल्पितं तथा वैश्वानरमूर्धत्वादिकम् अपि इत्येव युक्तं तच्च जठराग्नौ अपि सम्भवति। ब्रह्मसुतिरपि द्युमूर्धत्वादिसादृश्यात् गौणतयोपपद्यते। ब्रह्मणोऽपि हि द्युमूर्धत्वादिकम् अग्निर् वर्तते द्युमूर्धत्वादिकं कल्प्यमानम् अपि द्युप्रदेशादिव्यापक एव कल्पनीयम्। तद्युप्रदेशादिव्यापकत्वम् अत्र द्युमूर्धादिकं तत्र वैश्वानरस्य अवयवेषु मूर्धा चक्षुंसि और पस्तिः इत्यादि अवयवेषु तत्तद्बुद्धिः क्रियते। तेन वैश्वानरस्य द्युप्रदेशादिव्यापकत्वम् एव ऊहनीयम्। तदा तृतीयमहाभूतरूपो तृतीयमहाभूतं किं वह्नि अग्निः अग्निर्वैश्वानरोऽस्तु यो भानुना पृथिवीं द्यामुतेमाम् आतता न रोदसी अंतरिक्षम् इति तस्यैव त्रैलोक्यव्याप्तिश्रवणात् जाठररूपेण तस्य पुनः पुरुषान्तः प्रतिष्ठितत्वात् च तस्मात् जाठराग्निरेव वैश्वानरः। यदि तु पठ्यते यदि तु आत्मब्रह्म पुरुषश्रुतीनां ब्रह्मण्यपि चेतनत्वेन सन्निकृष्ट एव गौणीवृत्तिः कल्पनीया तदा तृतीयभूताभिमानी देवता वैश्वानरः अस्तु। विश्वस्मा अग्निं भुवनाय देवा वैश्वानरं केतुं मह्ना कृण्वन् इत्यादिषु तृतीयमहाभूत इव वैश्वानरं द्वादशकपालं निर्वपेत इत्यादिषु फलदात्र्यां तदभिमानी देवतायामपि वैश्वानरशब्दस्य प्रयोगदर्शनात्। कथञ्चिदपि वैश्वानरो न परमेश्वरः परिच्छिन्न परिमाणश्रवणात् इति पूर्वपक्षसंक्षेपः। सिद्धान्तस्तु परमेश्वर एव वैश्वानरः। वैश्वानरः जाठराग्न्यादिश्रुतित्वेन अभिमतयोः अग्निवैश्वानरशब्दयोः अंतर्यामिनि परमेश्वरेऽपि वृत्त्या तत्साधारण्यात् तद् जाठराग्नि अवच्छिन्नः पुरुष एव भवति। विद्यायां परमेश्वरः वैश्वानरः जाठराग्न्यादिश्रुतित्वेन अभिमतयोः अग्निवैश्वानरशब्दयोः अंतर्यामिनि एव वृत्त्या साधारण्यात् व्यवहारः भवति। तो परमेश्वर एव वैश्वानरः और स एव वैश्वानरः जाठराग्निः। रोहनो जाठराग्न्यादिसाधारण्यं भवति। एकत्र धर्मशास्त्रे एवं लिखितं रामचन्द्रमावहः एवम् महापातकिनः भवन्ति अपान्तेयाः भवन्ति तेषां जठराग्नौ तेषां जठराग्निं परमेश्वरः जहात् परित्यजे। तेभ्यः यत् अशितं पीतं तत् जठराग्नि अवच्छिन्नेन परमात्मना न स्वीक्रियते। ये करणपरम्परया एवं तर्हि पङ्क्तिवारणम् अपेक्षते। अपाङ्क्तेषु उपविश्य यत्किमपि अश्नीयते तो तत् केनापि परमेश्वरेण नैव स्वीक्रियते। अतएव भोजनादौ तर्ह्येव प्रोक्तं तत्र मृत्युर्विप्रान् जिघांसति आलस्याद् अन्नदोषाच्च मृत्युर्विप्रान् जिघांसति। यदि ब्राह्मणाः अन्न भक्ष्य विषये अवहिताः स्युः तर्हि एव तेषां तेभ्यः मुखतश्चरतोऽनुघासम्। ब्राह्मणानां विप्राणां मुखे न्यस्तं वैश्वानराय दत्तं भवति वैश्वानरे हुतं भवति। तो तर्हि एव भवति यदि तत्र कश्चित् सपाङ्पेयः स्यात्। सत्यं तत्र
कणादेनापि लिखितं यो हि तादृशः नास्ति तत्र तत्तं न भोजनीयं तत् भोजनं ये दुष्टाः सन्ति तेषां दुष्टेषु तत्र ब्राह्मणेष्वपि भोजनादिक्रिया न कार्यते। ब्रह्मशब्दादिभिः विशेष्यमाणत्वात् न जठराग्न्यादिषु तद्विशेषणं सम्भवति। अतः परमेश्वर एव वैश्वानरः। परमेश्वर पक्षे प्रमाणान्तरम् आह। परमेश्वर एव न तु अग्निः भौतो अग्निः तृतीयं महाभूतम् इत्यादि पुनः अस्य स्थूणानि खननन्यायेन अस्य पुनः स्थाप्यते। स्मर्यमाणम् अनुमानं स्यात्। स्मर्यमाणम् अनुमानं स्यात्। अग्निर्मूर्धा चक्षुषी चन्द्रसूर्यौ। ये चक्षुषी ये श्लोकः इदानीं न स्मरते। अग्निर्मूर्धा चक्षुषी चन्द्रसूर्यौ वाग्विवृत्ताश्च वेदाः सर्वभूतान्तरात्मा इत्यादि ये वाक्यं वर्तते। इत्यादिषु परमेश्वरस्य द्विलोकादिपृथिव्यन्तरूपत्वम् उक्तम्। तदित्थं भूतरूपं विह तस्य वा इतस्यात्मनो वैश्वानरस्य मूर्धैव सुतेजा चक्षुर्विश्वरूपः प्राणः पृथग् वर्तमात्मा वर्तमात्मा वर्तमा संदेहो बहुलो वस्तिरेव रयिः पृथिव्यैव पादौ इत्यत्र प्रतिज्ञापमानं तस्य परमेश्वरत्वे लिंगम्। स्मर्यमाणम् अनुमानं स्यात्। परमेश्वर पक्षे उपरि तु प्रोक्तं परमेश्वरस्य एकं सूत्रम् अतैव जाठरः इत्येव वर्तते। तत् सूत्रं कैश्चित् केनापि न स्वीकृतम्। विशेषण भेदव्यपदेशाभ्यां च नेतरौ। रूपोपन्यासस्य तद्यति ये तस्यैष घोषो भवति अमेतत् कर्णो विधाय शृणोति स यदा उत्कर्मिष्यन् भवति नैनं घोषं शृणोति। इति जाठराग्नौ प्रयोगदर्शनात् वैश्वानरपदस्य प्रयोगदर्शनात्। तो प्रास्मर्यमाणम् अनुमानं स्यात् इत्यस्य ये श्रीकण्ठभाष्यं जातम्। इत्यत्र प्रतिविज्ञायमानं तस्य परमेश्वरत्वे लिङ्गम्। स्मर्यमाणम् अनुमानं स्यात् द्युलोकादीति अग्निशब्दो मंत्रे द्युलोकपरः। ये द्यु अग्निशब्दः द्योतनात् मन्ये। अग्नि अत्र नैरुक्तिकी व्युत्पत्तिः अग्नीति पदस्य द्योतनात् द्युलोकपरः। असौ वावलोको गौतमाग्निः इति श्रुतौ अग्निशब्दस्य तत्र प्रयोगदर्शनात् इति भावः। सुतेजाः विश्वरूपाः पृथग्वर्त्मात्मा बहुलो रयिः इति शब्दैः पूर्ववाक्ये सुतेजस्त्वादिगुणयोगिततया वर्णितानि द्यु सूर्य वायु आकाश जलानि युक्तानि। सुतेजारूपः तत्र रयि इति शब्दैः पूर्ववाक्ये सुतेजा रयि इति वर्णितानि द्यु सूर्य वायु आकाश जलानि युक्तानि। पूर्ववाक्यैः प्रतिस्थात्व गुणयोगितया उक्ता पृथिवी सप्तस्य एव अनूदिता। पृथिवी स्वशब्देनैव अनूदिता। संदेहः सम्यग् उपचितो देह नाविकण्ठ मत्तदेशः। संदेहो बहुलं तत्र संदेहः किं भवति? संदेहः देहनाभिकण्ठ मध्यदेशः। एवं च द्युमूर्धत्वादिकल्पनस्य परमेश्वर इव जाठरादिषु अपि संभवेपि परमेश्वर एव श्रुतियन्तरे प्रसिद्धत्वात् ह्य प्रति अभिज्ञानमानं तमेव गमयेत् इति भावः। अस्य अस्य सूत्रस्य यदि अतीव संक्षिप्तं वर्तते और अस्य शिवार्गमुनिदीपिका भी बहु संक्षिप्ता वर्तते।
शब्दादिभ्यो अंतःप्रतिष्ठानात् च नेति चेत न तथा दृष्ट्युपदेशाद असंभवात् पुरुषम अपि चेनम अधीयते। शब्दादिभ्यः प्रतिष्ठानात् च तन्न भवति, अर्थात वैश्वानरः परमेश्वरः न भवति इति चेत न तथा दृष्ट्युपदेश संभवात् पुरुषम अपि चेदम अधीयते। तथा उपदेशस्य संभवात् तथा दृष्टि उपदेशः तथा दृष्टिः अनेन तादृशः उपदेशः अपि संभवति, अत एव पुरुषम अपि च एनम अधीयते। अग्निर्वैश्वानरः जाठराग्निः परमेश्वरः भवति और पुरुषः अपि भवति। शब्दादिभ्यो अंतःप्रतिष्ठानात् तन्न भवति पुरुष न भवति इति चेतना तथा दृष्टिउपदेशात् असंभवात्। य एषो अग्निर्वैश्वानरः हृदयं गार्हपत्यो मनो अनुहार्य पचन आस्यमाहवनीय तद्यत् भक्तं प्रथमम् आगच्छेत् तद् होमीयं सयां प्रथमामाहुतिं जुहोति इत्यादिषु प्रतिपन्नेभ्यो अग्निशब्दाग्नित्रयकल्पना प्राणाहुति आधारत्वेन सयोः ऐनम् अग्निं वैश्वानरं पुरुषविधं पुरुषोऽन्तःप्रतिष्ठितं वेद इति श्रुतात् पुरुषान्तःप्रतिष्ठितत्वलिङ्गात् च जाठरो अग्निरेव नासौ परमेश्वरः इति चेत् न। सूत्रार्थः इदानीम् अनेन स्पष्टं भवति। शब्दादिभ्यो अंतःप्रतिष्ठानात् न अर्थात वैश्वानर एव न तो परमेश्वरः इति चेत् न। ये सूत्रस्य पूर्वार्धे विप्रतिपत्तिः, द्वितीये तस्य समाधानम्। एतत् समभिव्याहृतात् अग्निवैश्वानर शब्दाौ अग्नेः अंतर्यामिनि तस्मिन् पर्यवस्यत इति यदुक्तं तत् न उक्तं न युक्तं। स एषो अग्निर्वैश्वानरो यत् पुरुष इत्येतदनन्तरं हि सयो हैनम् एव अग्निम् इत्यादि वाक्ये पुरुषशब्देन उक्तस्य पुरुषविधः शब्देन पुरुषसादृश्यम् उच्यते। तत्र अभि इति समुच्चितम्। वाक्यं किं वर्तते अस्य किञ्चित् श्रीकण्ठभाष्यं वक्ष्यामः। शब्दादिभ्यो अंतःप्रतिष्ठानात् य एषोऽग्निर्वैश्वानरः हृदयं गार्हपत्यो मनो अनुहार्यपचन आस्यमाहवनीयं तद् यद्भक्तं प्रथमम् आगच्छेत् तद् होवीयं सयां प्रथमाम् आहुतिं जुह्यात् इत्यादिषु प्रतिपन्नेभ्यो अग्निशब्दात् अग्नित्रयकल्पन प्राणाहुत्याधारत्वेभ्यः सयो हैनम् अग्निं वैश्वानरं पुरुषविधं पुरुषे अन्तः प्रतिष्ठितं वेद इति श्रुतात् पुरुषान्तःप्रतिष्ठितत्वलिङ्गात् जाठरो अग्निरेव नासौ परमेश्वरः इति पूर्वपक्षः। तन्निवार्यते जाठराग्निरूपतया उपास्यत्वेन उपदेशात्। केवलस्य जाठराग्नेः त्रैलोक्यशरीरत्वादि असंभवात् च। किञ्च एषो अग्निर्वैश्वानरः यत् पुरुषः इति एनं वैश्वानरं पुरुषम् अपि अधीयते। अत्र शाखान्तरीयन्यायेन पुरुषम् अपि अधीयते वाजसेयिनः। निरुपाधिकपुरुषशब्दवाच्यस्तु परमेश्वर एव तेन इदं पूर्णं पुरुषेण सर्वं व्याप्तम्। महानारायणीये तेन इदं पूर्णं पुरुषेण सर्वं व्याप्तम् इति श्रवणात् अतः परमेश्वर इति उक्तम्। तत्र परमेश्वरः युक्तम् और यत्र पुरुष एव परमेश्वरः नहि इति वादिना आशंक्यते तत्र पुरुषश्च चकारेण पुरुष अपि भवति। अर्थात् पुरुष एव किं निरुपाधिकपुरुष एव परमेश्वरः। निरुपाधिकपुरुषः किं पुरी इत्यादि उपाधिं विना पुरुषशब्दवाच्यः परमेश्वरः। यावत् पुरीं पुर्यां शेते इति पुरुषः यद्वा योगिनां अपरामृष्टः पुरुषविशेषः ईश्वरः इत्यादिवत् स्यात् तो तत्र अस्मिन् पक्षे पातञ्जलानां पक्षे निरुपाधिकपुरुषः भवति ईश्वरः
और निरुपाधिकपुरुषशब्दवाच्यः भवति परमेश्वरः। तेनेदं पूर्णं पुरुषेण इति महानारायणश्रुतिः अस्य उपोद्बलकत्वेन प्रस्तूयते। न तो प्रसिद्धद्युप्रदेशादि व्याप्त्वापादक व्याप्ति आपादकम् इति जाठरे द्युमूर्धत्वाद्यसंभव परिहारं द्योतयितुम् एव शब्दात्। जाठराग्नि यदि केवल जाठराग्नि तस्य द्युमूर्धत्वादि तस्य न संभवति जाठराग्नेः और इत्यादि ग्रहीतुं शक्योऽपि पुरुषान्तः प्रतिष्ठितत्व हेतु सूत्रे पृथग् निर्दिष्टः परिहाराभिप्रायस्तु अयं न केवल परमेश्वरोपासना इह उपदिश्यत इति अभ्युपगम्येत किन्तु जाठरावच्छिन्न तदुपासनोपदिश्यत इति। अतो न जाठर श्रुतिलिंग विरोधः। ये आहिताग्नयः भवन्ति तेभ्यः अन्यत् केवलं जाठर अग्निरेव तेभ्यः परिचर्यते। आहिताग्नीनां भवति जाठराग्निरेव। जाठ अग्न्ये अवच्छिन्न चैतन्यं वैश्वानरः स एव पुरुषः। अतएव पुरुषे सति अपि कापि हानिर् न भवति, सिद्धान्तहानिर् न भवति। तत् किन्तु पुरुषे किं स्यात्? पुरुषे पुरुषः स्यात् न तो पुरुषः कीदृशः स्यात्? अनुपहितः, उपाधिरहितः पुरुषः स्यात्। उपाधिरहितः पुरुष एव परमेश्वरः। अतो जाठरे प्रसिद्धद्युमूर्धत्वादिकल्पनालम्बनस्य त्रैलोक्यव्यापित्वस्याभावात् तत्र द्युमूर्धित्वादिकपदेशो न भवति। जाठरे द्विप्रवृत्तीनां मूर्धत्वादिव्यपदेशः तन्नियमन शक्तं प्रति समञ्जसो भवति। तो यदि अत्र परमेश्वरः एवं विधः परमेश्वरः ये वैश्वानरस्य यथा ध्यानं किं भवति तस्य वा एतस्य आत्मनो वैश्वानरस्य मूर्धैव सुतेजा इत्यादि कल्पनया सावयवत्वकल्पनया तत्र जाठराग्नि अवच्छिन्न जाठर अग्नि अवच्छिन्न वैश्वानरे और या जाठराग्निः तत्सर्वं संभवति। किन्तु यदि वैश्वानरः केवलम् अग्निमात्रं तत्र स्यात् तत्र जठरावच्छिन्न अग्नेः त्रैलोक्यव्यापित्वं मूर्धादिव्यपदेशः तत्र न संभवति। तन्नियमनशक्तं प्रति समञ्जसो भवति, अन्यथा असमञ्जस। अतएव सहस्रशीर्षा पुरुषः सर्वाननशिरोग्रीवः सर्वतः पाणिपादं तत् इत्यादि श्रुतिषु सुरनरतिर्यगादीनां शीर्षादि नियच्छन्तं प्रत्येव तेषां शीर्षादिरूपत्वं व्यपदिश्यति। जाठरस्तु उपासकमूर्धादि चुबकान्ता अवयवरूपाणामपि द्युप्रभृतीनां नियमने न नियमने शक्तः। जाठराग्निः स्यात् चेत् तो तत्र मूर्धादि चुबकान्त अवयवेषु अत्र ये विमितं प्रभुविमितं ये तेषां मते विमानं वामनी वैत्यस्ते वैश्वानरान् येषां वैष्णवादीनां मूर्धादि चुबकान्तानाम् एव तत्र विमितम् इति पदेन निर्देशः भवति। शीर्षादि रूपत्वं व्यवदिश्यते। जाठरस्तु उपासक मूर्धादि चुबकान्त अवयवरूपाणि रूपाणाम् अपि द्युप्रवृत्तीनां न नियमने शक्तः। जाठर उपासक जाठराग्निः एव यदि स्यात् तस्य उपास्यत्वं स्यात् तो तत्र मूर्धादि चुबकान्त अवयवरूपाणाम् अपि तत्र द्युप्रवृत्तीनां तत्र नियमने शक्तः न भवति। तत्र येषां व्यापकत्वाभावात् अतस्तत्र द्युमूर्धत्वादि समञ्जसं न भवति। परमेश्वरे तु सर्वनियन्तरि तत्समञ्जसम्। यदि केवलं जाठर अग्निः वैश्वानरस्यैव पार्थक्येन उपास्यत्वं स्यात् चेत् तत्र येषां तत्र नियमनं न भवति, असमञ्जसं भवति। और यदि परमेश्वरः तत्र तु समञ्जसं। प्रसिद्धं च मुण्डकोपनिषदि दिव्यो ह्यमूर्तः पुरुषः इति मंत्रे सकल प्रपंच बहिरंत प्रदेश व्याप्ति उक्ति उन्मेष पूर्णत्व प्रवृत्ति निमित्तत्वेन पुरुष शब्देन प्रस्तुतस्य
परमेश्वरस्य अग्निमूर्धा इति वर्णितं द्युमूर्धादित्वं मूर्धत्वादिकम् ये इति सम्प्राप्ता शिवमणि त्रिपाठी जी स्वामीचरण। यथा अग्रे बहुधा पठ्यते। अत्र हि द्युमूर्धत्वादिव्यपदेशानन्तरं यत्पुरुष इति प्रसिद्धानुवादः। स एषो अग्निर्वैश्वानरो यत्पुरुषः। तत्र यत्पुरुषः पुरुषश्च पुरुषम् अपि एनम् अभिधीयते। ये सूत्रे वर्तते पुरुष, तत्र पुरुष इति निरुपाधिकपुरुषः। जी अत्र हि इत्यने भाष्यं स्वामीचरण टीका। शिवार्कमणिदीपे भाष्यं तु अस्माभिः पठितमेव। जी येष एव द्विमूर्धत्वादिशाली पुरुषो अत्र वैश्वानरशब्देन उक्त इति प्रतिपादयितुम् एव स एषोऽग्निरवैश्वानरो यत्पुरुषः इति पुरुषमप्येन वैश्वानरम् अभिधीयते वाजसनेयिनः। अत्र हि द्विमूर्धत्वादिव्यपदेशानन्तरं यत्पुरुष इति प्रसिद्धानुवादः। तथात्वेन न मिलति, क्व पठ्यते इति न मिलति। जी टीकायां पश्यामि स्वामीचरण। टीकायाम् अत्र 90तमः पृष्ठः उद्घाट्यते। 390 पृष्ठः। जी तत्रैव अस्मि स्वामीचरण। न चास्य वाक्यस्य इतः और चास न च केवल जाठरोपासना इतः स्वामीचरण। नैनमः पूर्वं वर्तते। अच्छा, इतः पठ्यतम् औपचारिकस्तदवहेदव्यपदेश इति उक्तं पुरुषविधमित्यग्रे तत्सादृश्य प्रतिपादनात् पूर्वोत्तरभाष्यवाक्यगतो गतयोः पुरुषशब्दयोः ऐकार्थ्यस्य एव उचितत्वात् इति वाच्यम्। तो पुरुषशब्दयोः ऐकार्थ्यम् अर्थात् परमेश्वर पुरुषशब्दयोर् ऐकार्थ्यम् एव उचितम्। श्रवणम्। जी उत्तरवाक्ये उत्तरवाक्ये पुरुषेन्तः प्रतिष्ठितम् इति पुरुषशब्दस्य मनुष्यादिजीवपरत्वेन तदेक वाक्य वाक्यादिसादृश्यम् एवं स्पष्टं वाक्यपठितस्य वाक्यपठितस्य शब्दान्तरस्यापि तद्विषय। तदविषयत्वोपपत्तेः। यदि पुरुषशब्दः अर्थान्तरे गृहीतं स्यात् तर्हि अस्य संगतिः कथं स्यात्? पुरुषे अन्तःप्रतिष्ठितम् इति पुरुषशब्दस्य मनुष्यादिजीवपरत्वम् अपि यदि अर्थः स्यात्, मनुष्यादि ये पुरुषशब्दः कदाचित् मनुष्यादि सामान्येन अपि सामान्यतया अपि पुरुषः इति पुरुष इति पदं क्वचित् मनुष्यादिषु अपि अस्य रूढिः भवति। तो तत्सर्वं व्यावृत्य पुरुषशब्दान्तरस्यापि तद्विषयत्वोपपत्तिः संभवति हि मूर्धादि अवयवत्वमात्रेण मनुष्यादि सादृश्यम्। वैश्वानरः इत्यस्य व्युत्पत्तिः कीदृशी? विश्वश्च नरश्च असौ इति वैश्वानरः। यथा अस्मदादीनां नराणां शिरः, पाणिः, पाद, जठरः इत्यादि अवयवः भवति, एवमेव वैश्वानरस्य विश्वाकृति नरः भवति वैश्वानरः। तो संभवति हि मूर्धाद्यवयवत्वमात्रेण मनुष्यादि सादृश्यम्।
एवं अर्थाभ्युपगमेन पुरुषात्मक ब्रह्मश्रुतीनां मुख्यार्थत्वस्य व्यवस्थापन संभवेपि अर्थान्तराभ्युपगमेन तासाम् औपचारिकत्वकल्पनं न युज्यते। न च अस्मिन् पक्षे अग्निः वैश्वानरश्रुत्योः मुख्यार्थत्यागः परम्परया प्रवृत्तिनिमित्ताश्रयेऽपि शक्तिसद्भावात्। ननु तथापि जाठरलिङ्गानि परमेश्वरे न संगच्छन्ते। तथा हि प्राणहुत्याधा प्राण प्राणाहुत्याधारत्वं तावत् प्राणाहुतिद्रव्यस्य अन्नस्य पाचके जाठराग्नौ एव संगच्छते। अवाढव्यानि सुरभीणि कृत्वे इति श्रुतितः प्रत्यक्षतश्चाहुति द्रव्याधारत्वेव आरः तत् पाचकश्च तं प्रत्येव आयतनकल्पना औचित्यात्। प्रतिज्ञा किं? ततश्च गार्हपत्यादि आयतनकल्पनम्। आयतनम् आधारत्वं, प्राणाधारत्वं, प्राणाहुति आधारत्वम् इत्येव गार्हपत्यादि आयतनकल्पनम् अपि। आयतनम् आस्ये तत्र गार्हपत्य आहवनीय अनुहार्या पचनम् इत्यादीनां जठर नाभिः और मूर्धा इति स्थानानि यत् प्रोक्तानि तत्र जाठरं प्रत्येव युज्यते। तत्र सम्पूर्णं तत्र परमेश्वरे तद् न ऊहनीयं। परमेश्वरे तस्य संगतिः भवता किं भवति? अंके चेत् मधुविन्देत किमर्थं पर्वतं व्रजेत्। प्रसक्तार्थ प्रहाण अर्थांतर कल्पन दोषः भवतां ये जाठराग्नि इति स्थाने पुरुषः वा परमेश्वरः वा इति कल्पनायां प्रसज्यते। प्रसक्तार्थः प्रकरणे यद् उपनिषत् तत्तु प्रसक्तार्थः जाठराग्निरेव। तो भवता अन्यत्रस्मात् युक्तीन् आदाय परमेश्वरः पुरुषः वा इति किमर्थं तत्र स्थाप्यते इति पूर्वपक्ष। आहुति आधारः तत्पाचकश्च तं प्रत्येव आयतनकल्पना औचित्यात्। आधारत्वं प्राणादि आहुति आधारत्वं यत् तत्र वैश्वानरस्यैव भवति। ये बहुधा प्राणाग्निहोत्र कहते पंडित जी। किं स्वामीचरण? प्राणाग्निहोत्रं तत् न जानामि स्वामीचरण। हास्ये हूयते, मुखे हूयते। तद्भिरसंस्पृशन् ये प्रथमा पंचाहुतयः दीयन्ते हास्ये हूयते। हास्यमाहवनीयम् इति वैश्वानरविद्यां पुरस्कृत्य तत्र शाखान्तरीयेषु भिन्ना व्यवस्था भविष्यति तदहं न जानामि। किन्तु अस्मदादीनां पक्षे मुखे जठराग्निं दीपोद्दीप्तां विभाव्य मुखे भवता ज्ञायते के सन्ति? एक पंडित जी वर्तते अत्र कर्मकाण्डं नीरज भरद्वाज महाभाग। भवता भोजन विधि ज्ञायते ये वाजसनेयीनां शुक्लयजुर्वेदीयानां? नीरज महाभागाः न सन्ति किम्? ये सर्वे मन्ये लॉगिन कृत्वा क्वचित् अन्यत्र भोजनं भवति। प्राणाग्निहोत्रमेव कुर्वन्नात् तो प्रैक्टिकल एव क्रियते। भोजन विधाने आहुतयः मुखे प्रास्यन्ते। प्राणाग्नि आहुतयः तो वन्याधारत्वं प्राणस्य तत् अग्नि प्राणाग्नि आहुतीनाम् आधारत्वात् आधारः तं प्रति एव आयतन कल्पना उचितम्। साक्षात् किन्तु अत्र भागवतानां कि तद् ब्राह्मणानां मुखात् अहमेव अश्नामि इति तत्र वाक्यं वर्तते। तो भगवान् तेषां जठराग्नौ अवच्छिन्नः सन् भगवान् एभ्यः यत् किमपि अश्नीयते तत्सर्वं भगवान् स्वीकरोति इत्येव ऊहनीयं। पुरुषान्तप्रतिष्ठितत्वमपि पुरुषे पर्याप्तवृत्तौ तत्रैव स्वारसिकम्। तत्रैव नाम जठराग्नौ
इदं भावयति तस्मिन्नन्तःपुरुषे ज्योतिरिः इति प्राप्तसिद्ध्यनुसारी च। यदि अंतःपुरुषे ज्योति और पुरुषांतः प्रतिष्ठितत्वम् इति अपि अधिकं नियुज्यते तर्हि अपि अग्नेः वैश्वानरस्य जाठराग्निः भवति इत्यस्मिन् कापि बाधा न भवति और परमेश्वरः वा पुरुषः वा इति कश्चित् नापि स्वीकुर्यात्। अग्रे पठ्यताम्। इदं वावत् तदिदम् अस् पुरुषैः इति श्रुत्यंतर प्रा श्रुत्यंतर प्रसिद्ध्यनुसारी च। तस्माद् अग्निः वैश्वानरश्रुत्योः प्रवृत्तिनिमित्त साक्षात् आश्रय विषयत्वरूप औत्सर्गिकार्थलाभेन अनुगृहीतस्य बहुलिंगानुग्रहस्य लाभाय पुरुषात्म ब्रह्मश्रुतीनां गौणित्वाङ्गीकारो न दोषयति चेत् न अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापान समायुक्तः पचाम्यन्नं चतुर्विधम् इति प्राणाहुति द्रव्य पक्तिप्रस्य जाठरान्तर्यामिणी परमेश्वरेऽपि प्रसिद्धतया जाठरान्तर्यामी रूपेण प्राणाहुति द्रव्याधारत्वस्य आयतन त्रयकल्पनस्य पुरुषेन्तः प्रतिष्ठितत्वस्य च तत्रापि उपपत्तेः। यदिदम् अस्मिन् अनन्तः पुरुषे ज्योतिरिति विद्यांतरे पुरुषशब्दस्य सवा एष पुरुषो अन्नरसमय इति अत्रैव शरीरपरतया अत्र पुरुषेन्तः प्रतिष्ठितम् इति पुरुषशब्दस्य पुरुषविधम् इति शरीरवत् पर पुरुषशब्द चतुर्विधा सोऽयं पुरुषविधा इति अस्मिन् तैत्तिरीय उपनिषदि वर्तते। पुरुषविधम् जी समभिव्याहारेण शरीरवत्वपरतया न च भिन्नार्थत्वेन तत्र प्रसिद्धेः अत्रापि अत्र अनुपयुक्तत्वाच्च तस्मात् जाठरो वैश्वानर इति अग्रे न देवताभूतं च यतोऽयं वैश्वानरः त्रैलोक्यशरीरकः पुरुषशब्दवाच्यश्च। यदि केवलं जाठरं तर्हि त्रैलोक्यशरीरत्वानुपपत्तिः पुरुषवाचकस्य पुरुष निरुपाधिकपुरुषवाचकत्वम् अत एव न देवता अग्निः न तृतीयं भूतम्। ये देवताग्निः किं भवति? देवताग्निः अग्निर्देवता वातो देवता इति अग्निः अत्र नास्ति। वैश्वानर अग्निः इति पदेन अत्र पुरुष एव परमेश्वर एव न तु अग्निर्देवता। किं वर्तते? सुवर्णवर्णममलं ये अग्निदेवता भवति। चतुश्रृंगः और छाग आरूढ़ शुश्रुवादी हस्तः अग्निदेवता देवता विशेषः जाठराग्नि इति वैश्वानर अग्नि इति पदेन न निर्दिश्यते, किन्तु न तृतीयं जाठराग्निः। तृतीयं किं? पंचमहाभूतेषु तृतीयं भवति अग्निः। भौताग्निः न भवति, देवता अग्निदेवता न भवति, और भूतं वा तृतीयं भूतम् अर्थात तृतीयं भूतम् अग्निः। इह जाठराग्निरूपतया उपास्यत्वे सिद्धे परमेश्वरस्य अग्निशब्दवाच्यत्वे तद्योजनाभेदम् आचार्यान्तराणां दर्शयति। साक्षादप्यविरोधम् जैमिनी। ये अत एव न देवता भूतं च देवतानाम् अग्निदेवता। ये अग्निदेवता भवति, अग्निः अस्य ध्यानं भवति। अग्निं वन्दे जातवेदम् इत्यादि सुवर्णवर्णममलम् इत्यादि ध्येयः अग्निदेवता जाठराग्नि वैश्वानरः न भवति। तच्च भूतं वा तृतीयं भूतम् अग्निः पृथ्वी अप तेजो वायु आकाश इत्यादिषु अंतर्भूतम् अग्निः जाठराग्निः न भवति, किन्तु परमेश्वर एव और भंग्या पुरुष एव पुरुषश्च। इह जाठराग्नि रूपतया उपास्यत्वे सिद्धे परमेश्वरस्य अग्निशब्दवाच्यत्वे तद्योजना भेदम्
आचार्यान्तराणां दर्शयति साक्षादप्यविरोधं जैमिनेः अस्य विचारः श्वः भविष्यति न अवश्यम् अग्निरूपतया उपास्यत्वाद् एव इदमग्निशब्दः शब्दसामानाधिकरण्यम् बॉबी भट्ट जी ये प्रणम्यन्ते स्वामी चरण ಈ ಅಕ್ಷಿಮಾತ್ರ ವಿಸರತ್ ಶಿಖಂ ಶಿವೆ ವನ್ನಿಮದಗ್ಧೋ ವರ್ಣಿಃ ಸ್ವೋದಯೇ ಯದಾನಿಂ ಕುಂಡಲಿನಿ ಶಕ್ತಿರೂಪಾ ಭವತಿ ಜಾಗರ್ತಿ ಹೇ ಶಿವೆ ತದಾನಿಂ ಶಕ್ತಿಜೃಂಭಣಂ ದೃಶಸಿ कीदृशं शक्तिजृंभणं अग्निकुंडलिनी रूपेण वर्णिकुंडलिनी रूपेण और चंद्रकुंडलिनी रूप चंद्रकुंडलिन्याः अत्र पृथक् उल्लेखः नास्ति ग्रस्तकालतनुभभानुमत्कला कालतनुः कालः शरीरम् अस्येति कालतनुः सा अनुमत्कला भानुमती द्वादशकलात्मिका स्वोदये दिशति इदानीं स्वोदयकायाः उदये सति शक्तिनिर्हणं दिशति इत्यस्य संक्षिप्तो अभिप्रायः अथ इदानीं सकलप्रमाता अस्मदादिसदृशः साधकः साधकः कथम् एतत् स्वयं यत्नेन एवं जानाति यद्वा भगवत्या अनुग्रहीतेन एवं जानाति भगवत्या अनुग्रहेणैव एवं जानाति भगवत्या अनुग्रहीतः स एवं जानाति इत्यस्य अग्रिमे श्लोके निरूपणं क्रियते वन्यसूर्यौ प्रकाशकरौ यत्र यत्र विन्यस्य स्वयं शक्तेरैव वैभवं जगति विराजत इति उपक्रमति अक्षिमात्र विसरत्कं शिवे अक्षिमात्र विसरक्षिखं शिवे वह्निमुदग्रमुदरे वितन्वति वह्निमुग्रमुदरे विदन्वति ग्रस्तकालतनुभभानुमत्कला ग्रस्तकालतनुभभानुमत्कला उदये दिशसि शक्तिजृम्भणम् सोदये दिशसि शक्तिजृम्भणम् अस्य विचारः जातः जी। अत्र ते सदसदर्थशून्यता तत्र ते सदसदर्थशून्यता निर्वृतिर्जयति यत्र विश्रमः निर्वृतिर्जयति यत्र विश्रमः त्रितत्करणगोचरोच्चिता मातृतत्करणगोचरोच्चिता काल्यकालमनुतल्लयो काल्यकालमनुतल्लयोस्तु मे अस्यापि विचारः यः कृतम् अस्मात् तत्र काल्यकालः अर्थात् अनपेतार्थे बाहुलकाद् यत् प्रत्ययः अत्र कृतं प्रसिद्धजगद्भक्षकः कालात् अभिन्नः लोकक्षयकृत् प्रवृत्तः जगद्भक्षकात् कालात् अभिन्नः अविनाभावं प्राप्त एवं मम क्यापि यदि काली इति सम्बुध्यन्तं स्यात् अकालं मनु तल्लयोस्तु मे तो काली इति सम्बुध्यन्तं हे मातः अकालमनु अकालकालातीतं त्रिकालावाक्यम् अर्थात् अक्रमं कालमनु कालम् अनु तत्र यत् परिप्रोक्तं यद् विश्रमः यत्र विश्रमः और विश्रमः भवति आनन्दः भवति और विश्रान्तिर्भवति आनन्दः भवति और चमत्कारः भवति तत्र मेलयः भवति तु तद्विस्यात् भगवत्या अनुग्रहीता अनुग्रहार्थं तत्र अनुग्रहः किं तत्र मे लयः भवतु लयः हि नाम फललाभे विश्वम् आत्मसात् पश्यति फलः किं फलं किं फलस्य कृते मम फललाभः भवति देव्याः अनुग्रहेण न हि इच्छानोदनं तस्य प्रेरकत्वेन वर्तते किन्तु अपि तु आत्मबलस्पर्शात् पुरुषः तत्समः भवेत् तत्समं भवेत् आत्मबलस्पर्शाय एव भगवत्या आराधना क्रियते कालिदास क्षेपमम्ब वितनोति सञ्चका वितनोति
तद्ग्रहश्च सहसा परत्रये तद्ग्रहश्च सहसा परत्रये क्रमः खलु सकाल ईश्वरे अक्रमः स खलु काल ईश्वरे यमुष्य भवति च काल्यसौ। प्रत्यमुष्य भवति च काल्यसौ। अत्र कालग्रासकारिणी कालग्रासकारिणी भगवती तत्र क्रमस्तोत्रे उक्तम् महाकालमलं ग्रसन्ति महाकालम् अपि यद्वा कालाग्निरुद्रः कालाग्निरुद्रः लयमेति यस्य कालाग्निरुद्रः अपि काल एव स यस्यां लयम् एति तादृशी भगवती कालकाली शब्दयोरर्थावगमाय कलनपदार्थावगमः। कल इति धातोः किलविलक्षेपे एको अर्थः, कलगतौ द्वितीयः, कलसंख्याने तृतीयः, कलशब्दे इति चतुर्थः। धातुचतुष्टयस्य पञ्चार्थाः सम्पद्यन्ते। क्षेपो ज्ञानं च संख्यानं गतिर्नाद इति क्रमात् पञ्चविधः कलशब्दस्य अर्थाः। तेन काली इति पदस्यापि पञ्चविधा अर्थाः निष्पत्ति। तत्र अपुलशिवस्य कौलिकी शक्तिर्विश्वावभासनाय स्वातन्त्र्याख्य स्वीय इच्छाशक्त्या स्वात्मनो भेदं कृत्वा भिन्नान् प्राणिनः शुद्धये यद बहिरुल्लासयति तदेव क्षेपः। क्षेपे तत्र चित्तवृत्तीनां क्षिप्त विक्षिप्त किं भवति, क्षिप्त विक्षिप्त एकाग्र निरुद्ध इति पञ्चविधा भवन्ति चित्तभूमिकाः। तासु पञ्चभूमिकासु क्षिप्तभूमिका भवति बहिरुल्लासः। बहिर्मुखतया यत् कर्णेन्द्रियाणां प्रसरः तस्य नाम भवति क्षेपः। बहिरुल्लासितस्य अर्थात् भेदितस्य अविकल्पतया स्वाभेदेन परामर्शो ज्ञानम्। तत्र बहिरुल्लसितस्य अर्थात् अत्र बहिरुल्लसितानां वृत्तीनां स्वस्वविषयेभ्यः परावृत्य और एकाग्रभूमिकया तत्र चित्तवृत्तीनाम् एकाग्रभूमिकाम् अवाप्य तदनन्तरं तान् निरुध्य भवति समाधिलाभः। तत्र भवति प्रत्यवमर्शः ज्ञानम् इति न स्वीक्रियते आदपते। यत्र यत्र मनो याति तत्र तत्र समाधयः चलित्वा यास्यति कुत्र सर्वं शिवमयम्। तो बहिरुल्लसितस्य अर्थात् भेदितस्य अविकल्पतया स्वाभेदेन परामर्शो ज्ञानम्। तस्मात् भिन्नं स्वात्म स्वप्रत्यवमर्शः भवति। बहिरुल्लसितानां वृत्तीनां स्थितिः स्यात् न वा स्यात्। तेषु सत्सु अपि असत्सु अपि आत्मनः सद्भावः शिवात्मैक्य स्वप्रकाशात्मनः शिवस्य स्वात्माभेदेन अभ्युपगमः और तत्र स्वात्माभेदेन परमेश्वरे अवस्थितिः भवति। विश्वोन्मेषदशायां यद्वा विश्वप्रसरदशायाम् अपि महेशः भेदितस्य प्रमातृप्रमेयाभ्यर्धस्य इदन्नेदम् इति प्रतिनियततया अवस्थापनात् हेतोः संख्यानं विकल्पः। प्रथमः अस्य पर्यायः किमासीत्? क्षेपः। द्वितीयः संख्यानपदस्य ये संख्यान धातुः ये पञ्चविधार्थाः एकस्मिन्नेव गणे सन्ति, भिन्ने भिन्ने गणे वा रामसरायि सन्ति निर्गता सांपदा कल संख्याने इति अस्माकं ज्ञायते संख्यानं पुरित ज्ञानं संख्यानयोः इत्यपि क्वचित् वर्तते। कल तत्व संख्याने सन्ति सांपदा। धातु चतुष्टयस्य पञ्चार्थाः अत्र कल बिल कल शब्द संख्यानयोः शब्देति प्रसिद्धं। कल गतौ गत्यर्थधातु मन्ये कस्मिंश्चित् अन्ये गणे भविष्यति। कल बिल क्षेपे कल इत्यस्य किल बिल क्षेपे जी संकल आक्षेपे विचे तलयति काल्यते आक्षेप्यते इति अर्थः सांपदा। किल तो अत्र तो धातूनाम् अनेकार्थत्वात् इति नियमम् अनुसृत्य आगमशास्त्रानुसारी यः पञ्चविधो अर्थः ज्ञायते तस्य एकैकं कृत्वा विवेचनं क्रियते व्याख्यात्वेन।
कलक्षेप इति तु विक्षेपः इति जातं। तदनन्तरं यदि किमर्थं साक्षेपं कुरुते संख्याविकल्पः तस्तया अयं मत्तः पृथक् स्यात् इति सङ्कल्पात्मकः शब्द एव विकल्पः। तेन क्षेपं पृथक्करणं वितनोति बुद्धिपूर्वकं करोति। एतद्विकल्पात्मक क्षेपक्रियाया ग्रहो ज्ञानम् अवशिष्टेषु त्रिषु ज्ञानगतिनादेषु सहसा जायते। प्राणिनां स्वरूपात् पृथक्करणानन्तरं जायमानज्ञानगतिनादेषु भेदबुद्धिरेव प्राधान्यम् इति ध्येयम्। एकस्य अद्वयस्य तत्त्वस्य शिवशिवाख्यस्य क्रमाक्रमज्ञानं सकलप्रमात्रता तात्पर्येणैव भवति, न तु स्वरूपे तद्ज्ञानस्य कोऽप्यवकाशः। स्वरूपे तद्ज्ञानस्य तत्र स्वसंवेद्यत्वात् नास्ति कश्चित् ज्ञानज्ञातृज्ञेय विभागातीतात् विभागात् परतरत्वात् तत्र तादृशस्य ज्ञानस्य स्वरूपे नास्ति अवकाशः। ईश्वरे सकालक्रममाननपेक्षता अनपेक्षिता इत्यतः स अक्रमः खलु निश्चयेन निर्णीयते निर्णीतप्रायश्च। अमुष्य शिवस्य भेदं क्रमराहित्यम् अभिलक्ष्य प्रसिद्धा क्रमस्वरूपा काली कलनस्वभावा एतन्नामिका च भवति। प्रकाशनात्मा अपि अक्रमैव इति लोकव्यवहारः। ये प्रकाशनात्मा अपि अक्रम एव। ये सृष्टि स्थिति लय और तिरोधानं। तदनन्तरं भाषा इति पदवाच्यं प्रकाशनात्मा भाषा इति पदेन निर्दिष्टा तत्रापि अक्रम एव भवति इति लोकव्यवहारः। तो अक्रम एव तत्र समुच्चयार्थम् एवकारः अत्र नास्ति। एतान् सृष्टिस्थितिलयक्रमं व्यावृत्य अक्रमः भवति भाषाक्रमः। अमुं प्रति इति वक्तव्ये अमुष्य प्रति इति कथनं शिष्टप्रयोगात् सोढव्यम्। अमुष्य अमुं प्रति इति स्थाने अमुष्य प्रति इति शिष्टप्रयोगात् सोढव्यम्। तत्र शिष्टप्रयोगः महाकविप्रयोगदर्शनात् इत्यपि प्रमाणीक्रियते वैयाकरणव्यतिरिक्तेषु। वैयाकरणव्यतिरिक्तैः शिष्टप्रयोगदर्शनं महाकविप्रयोगदर्शनात् और नाटकादिषु प्रसिद्धत्वात् इत्यपि प्रमाणं क्रियते। शब्दार्थविभ्रमे क्वचित् प्रमाणत्वेन केवलं शाब्दिकेभ्यः एव तत्र यत् पातञ्जलानां मते यद् पाणिनीयं तदैव सिद्धम्। एतन्नामिका च भवति प्रकाशनात्मा अपि अक्रमेव इति लोकव्यवहारः। क्रमरूपापि त्वं शिवम् अपेक्ष क्रम इति स्मर्यसे चेत् न तव स्वरूपे यूनता आशङ्कनीया। न्यूनता वा न्यूनता त्वत्स्वरूपे न्यूनता शङ्कनीया। तत्र न्यूनता इति मन्ये अशुद्धं लिखितम्। यूनता इत्यस्य तु स्वल्पे अर्थे यूनता न भवति। भवति वा? ऊनता इति ऊन पर ध्यान है। यूनता इति पदं हाँ, ऊनता संत ऊन पर ध्यान है। ऊनता इति भक्तं बहुतम अर्थ ऊन परिहारे परिहारम अल्द्यो आता। न्यूनता तो नी उपसर्गा संबंध है। यूनता इति न कर्तुं न यूनता न भवति संसर्ग। यूनता इति पर्यायत्वेन न्यूनता इति पर्यायत्वेन न स्वीकर्तुं केवलम् ऊन वक्तुं शक्यते। मुद्रणत्रुटिः वर्तते न्यूनता जी शांपद जी चेत् न तव स्वरूपे न्यूनता शङ्कनीया। क्रमरूपापि शिवम् अपेक्ष अक्रमा इति स्मर्यसे तेन तव स्वरूपे न्यूनातिरेकित्वं न संभवति न भवति स्वातन्त्र्यबलात्। स्वातन्त्र्यं भगवत्याः परमेश्वरस्य स्वातन्त्र्यरूपा शक्तिः। कर्तुम् अकर्तुम् अन्यथा कर्तुं स्वातन्त्र्यं परमेश्वरस्य यतो हि भगवती। अतएव तत् स्वातन्त्र्यबलात् स्वातन्त्र्यबलं तत्र लिखितं तत् किं वर्तते
शिवदृष्टि शास्त्रे सोमानन्दनाथः लिखति। शिवः पृथिव्यादिरूपं कथं बिभर्ति तत् कथं च तेषु प्रविष्टः सन् ते एषु अप्रविष्टः अपि भवति तत्सर्वं स्वविभवेन स्वविभवबलात् स्वातन्त्र्यबलात् स्वप्रभावेन प्रभावेन इव एवं भवति इति तत्र लिखितं। न्यूनातिरेके तव स्वरूपे न्यूनातिरेकिता न भवति यतोहि तव स्वातन्त्र्यबलात् एवं संभवति भासितुम् उभयधा भासितुं समर्थः। अक्रमापि क्रमापि क्रमाक्रमयोः एकस्मिन्नेव अधिकरणे सहभुवा स्थितिः कथं स्यात् इति कृत्वा स्वातन्त्र्यबलात्। भगवता प्रोक्तं गीता अहं तेषु न ते मयि पश्चिमे योगमैश्वरम्। ये सम्पूर्णं श्लोकः भवता कदाचित् स्मर्यते रामचन्द्र शर्मा महाभाग। अहं तेषु न ते मयि मत्स्थानि सर्वभूतानि न त्वहं तेषु ते मयि। मत्स्थानि सर्वभूतानि न त्वहं ते मयि न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् अग्रे। पश्यन्नते सर्वाणि भूतानि मत्स्थानि अहं तेषु ते मयि न सन्ति पश्य मत्स्थानि भूतानि सर्वाणि भूतानि मयि स्थितानि पश्य किन्तु अहं तेषु नास्मि ते मयि न सन्ति पश्य मे स्वं योग ऐश्वर्येण एवं भूतान्यपि मत्स्थानि न सन्ति केवलं योगस्य ऐश्वरमेव द्रष्टव्यं भवद्भिः। तदा तात्विकतया तदतिरिक्तसत्ताकत्वं कुत्रापि न सङ्गीकर्तुं शक्यते आचार्य। नियमतस्तु यदि भूतेषु भगवान् व्याप्तः भूतानि अपि तत्र भवितव्यानि। सत्यं सत्यं परस्परसम्बन्धात् किन्तु न सन्ति इति महदाश्चर्यम् आश्चर्यवत् शरीरस्य धेनम्। तो स्वातन्त्र्यबलात् त्वम् उभयथा भासितुं समर्थासि। अक्रमापि क्रमरूपापि स्वातन्त्र्यबलात् भवत्याः भाषाक्रमे न न कोऽप्यसमञ्जसः न कोऽप्यसमञ्जसः। इदानीम् आकाशद्वये कालीरूपद्वयं हास्यास्पदम् इति शिष्यबुद्धिवैषद्याय समुपवर्णयन् कालीचर्चोपदेशेन मातरं स्तौति। आकाशद्वय इत्यनेन चिदाकाशे चित्ताकाशे वा मन्ये चिन्नवसि चिदाकाशे त्वं तमोपहारिणी अज्ञाननाशिनी बाह्यान्तर अंधकारनाशिनी च रुचिः शुभ्रवर्णा समाधिघनैः परमसाधकैः प्रत्यक्षीक्रियते। हे बहिर्घनवृते रुचिस्तमो हे बहिर्घनवृतिर्रुचिस्तमो हारिणी वहसि हास्यरूपताम् हारिणी वहसि हास्यरूपताम् त्वं च चिन्नवसि माययावृते त्वं च चिन्नवसि माययावृते अधिकार्यसि परैस्त्वमीक्षिता तद्धिकाल्यसि परैस्त्वमीक्ष्यता। हास्यताम् इति अत्र हारिणी वहसि हास्यरूपतां हास्यास्पदत्वम् इति यो अर्थः कृतम्। इति स्थाने अट्टहास्यं कुर्वती काली चण्डाट्टहासम् अकरोत् शिवदूती किं वदति चण्डीपाठेऽपि वर्तते। वहसि हास्यरूपतां वहसि तत्र आकाशद्वयेऽपि व्याप्त्या और तत्र अनवच्छिन्नत्वात् उभयोः अर्थात् आकाशव्यापिनी आकाशात् व्योमातीता अपि भवति। हास्यास्पदत्वम् इति स्थाने हास्यतां वहसि इति यस्य यद् भवत्याः यद् अट्टहासः क्रियते चण्डाट्टहासमशिवं शिवदूती चकारः किं वर्तते अग्रे किमस्ति प्राग्घनास्ति इति रोहितः। अट्टहासेन ये आरभट्याम् अट्टहासः भवति और अत्र भवति धीरोदात्तनायके नायिका विषये भवति मन्दहासः तरस्मेरः। धीरोद्धतनायिका विषये भवति धीरोद्धतनायिकायाः भवति उपहासः परिहासः प्रहसः वा प्रहसन्निव भारत। और आरभट्यां भवति अट्टहासः अटाट्टहासः वा। तो हास्यरूपतां भगवत्याः
हास्यरूपताम् अटाट्टहासं कुर्वत्या भगवत्याः रूपं व्योमद्वयो अवच्छेदकत्वात् एवं भवति। न हि व्योमद्वयं व्याप्नुवति भगवत्याः उपहास्यास्पदत्वं समीचीनं भवति वा? नहि कश्चित् उपास्य देवता विषये उपास्य देवता एवं कुर्वति हास्यास्पदत्वं गताः इति तत्र न भवति समीचीनम्। अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघः स्वात्मा परमार्थावभासने प्रणमात्म परमार्थावभासिते चिदानंद घन स्वात्म एकस्मिन्नेव पदे समाविष्टव्य। प्रणम्यन्ते स्वामी चाजी नारायण Kurang kau lagi ya 2 million. नारायण Ini grup